ॐ श्री गुरुभ्यो नमः। श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। Now, chapter 3, 27th verse practice. Okay. Repeat after me 3 times. प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः प्रकृतेः क्रियमाणानि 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 गुणैः कर्माणि सर्वशः One more time. प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा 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 कर्ताहमिति मन्यते कर्ताहमिति मन्यते कर्ताहमिति मन्यते कर्ताहमिति मन्यते अहङ्कारविमूढात्मा कर्ताहमिति मन्यते अहङ्कारविमूढात्मा कर्ताहमिति मन्यते अहङ्कारविमूढात्मा कर्ताहमिति मन्यते अहङ्कारविमूढात्मा कर्ताहमिति मन्यते प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः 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 अहङ्कारविमूढात्मा कर्ताहमिति मन्यते One. प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते Very good. Hari Om Tat Sat.